अभयप्रदान समयादार्तार्ति निर्वापणा दौदार्याधगशोषणादगणितश्रेयः पदप्रापणात् सेव्य श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनकैर्वात्सल्यमापादय आर्तत्राणपरायणस्य भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलश्च मेवागतम् इत्युक्ता भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रुतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो आर्तत्राणपरायणस्य भगवान् नारायणो मे गतिः ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भोः कृष्णाच्युत भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रकृता भो रक्ष मातुराम् युज्युक्ते क्षयवस्त्रसम्भृततन्युर्यो पालय द्रौपदीम् आर्तत्राणपरायणस्य भगवान् नारायणो मे गतिः यत्पादजनकोधन् त्रिजगतां पापौघविध्वंसनम् यत्पादाब्जनकोधकं त्रिजगतां पापौघविध्वंसनम् यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपद्मरजसा चापान्मुनेर्मोचितो आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमत्तमानसगतं ह्यौत्तानपादिध्रुवो पित्रा भ्रातरमात्तमासनगतं ह्यौत्तानपादिध्रुवो दृष्ट्वा तस्य ममारुरुक्षरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं ह्यार्तत्राणपरायणस्य भगवान् नारायणो मे गतिः आर्ता विषण्डा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति।
वात्सल्यादभयप्रदान समयादार्तार्ति निर्वापणा दौदार्याधगशोषणादगणितश्रेयः पदप्रापणात् सेव्य श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति रुवन्तमसुरम् तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनकैर्वात्सल्यमापादय आर्तत्राणपरायणस्य भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलश्चमेवागतम् इत्युक्ता भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रुतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो आर्तत्राणपरायणस्य भगवान् नारायणो मे गतिः ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भोः कृष्णाच्युत भो कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रकृता भो रक्ष मातुराम् युज्युक्ते क्षयवस्त्रसम्भृततन्युर्यो पालय द्रौपदीम् आर्तत्राणपरायणस्य भगवान् नारायणो मे गतिः यत्पादजनकोधन् त्रिजगतां पापौघविध्वंसनम् यत्पादाब्जनकोधकं त्रिजगतां पापौघविध्वंसनम् यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपद्मरजसा चापान्मुनेर्मोचितो आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमत्तमानसगतं ह्यौतानपादिध्रुवो पित्रा भ्रातरमात्तमासनगतं ह्यौतानपादिध्रुवो दृष्ट्वा तस्य ममारुरुक्षरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं ह्यार्तत्राणपरायणस्य भगवान् नारायणो मे गतिः आर्ता विषण्डा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रम् विमुक्तदुःखाः सुखिनो भवन्ति।
वात्सल्यादभयप्रदान समयादार्तार्ति निर्वापणा दौदार्याधगशोषणादगणितश्रेयः पदप्रापणात् सेव्य श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनकैर्वात्सल्यमापादय आर्तत्राणपरायणस्य भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलश्च मेवागतम् इत्युक्ता भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रुतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो आर्तत्राणपरायणस्य भगवान् नारायणो मे गतिः ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भोः कृष्णाच्युत भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रकृता भो रक्ष मातुराम् युज्युक्ते क्षयवस्त्रसम्भृततन्युर्यो पालय द्रौपदीम् आर्तत्राणपरायणस्य भगवान् नारायणो मे गतिः यत्पादजनकोधन् त्रिजगतां पापौघविध्वंसनं यत्पादाब्जनकोधकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपद्मरजसा चापान्मुनेर्मोचितो आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमत्तमानसगतं यौतानपादिध्रुवो पित्रा भ्रातरमात्तमासनगतं यौतानपादिध्रुवो दृष्ट्वा तस्य ममारुरुक्षरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं ह्यार्तत्राणपरायणस्य भगवान् नारायणो मे गतिः आर्ता विषण्डा शिथिलाश्च भीता घोरेषु या व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति।
वात्सल्यादभयप्रदान समयादार्तार्ति निर्वापणा दौदार्याधगशोषणादगणितश्रेयः पदप्रापणात् सेव्य श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनकैर्वात्सल्यमापादय आर्तत्राणपरायणस्य भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षोभयादागतः सुग्रीवानय पालयेन मधुना पौलश्च मेवागतम् इत्युक्ता भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रुतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो आर्तत्राणपरायणस्य भगवान् नारायणो मे गतिः ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भोः कृष्णाच्युत भो कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रकृता भो रक्ष मातुराम् युज्युक्ते क्षयवस्त्रसम्भृततन्युर्यो पालय द्रौपदीम् आर्तत्राणपरायणस्य भगवान् नारायणो मे गतिः यत्पादजनकोधन् त्रिजगतां पापौघविध्वंसनम् यत्पादाब्जनकोधकं त्रिजगतां पापौघविध्वंसनम् यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपद्मरजसा चापान्मुनेर्मोचितो आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमत्तमानसगतं यौतानपादिध्रुवो पित्रा भ्रातरमात्तमासनगतं यौतानपादिध्रुवो दृष्ट्वा तत्सममारुरुक्षरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं ह्यार्तत्राणपरायणस्य भगवान् नारायणो मे गतिः आर्ता विषण्डा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रम् विमुक्तदुःखाः सुखिनो भवन्ति।
इति श्रीकूरेशस्वामिकृत श्रीनारायणाष्टकं सम्पूर्णम्।